ನಮಸ್ಕಾರ ಭಕ್ತರೇ. ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀ ಸರ್ಪದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಈ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಸಕಲ ಸರ್ಪದೋಷ ಪರಿಹಾರವಾಗುತ್ತದೆ. ಜೀವನ ಸ್ವರ್ಗದಂತಾಗುತ್ತದೆ. ಸರ್ಪದೇವರು ತುಂಬಾ ಬೇಗ ಪ್ರಸನ್ನರಾಗುತ್ತಾರೆ ಮತ್ತು ಜೀವನದಲ್ಲಿ ಪ್ರಸನ್ನತೆಯನ್ನು ತುಂಬುತ್ತಾರೆ. ಹಾಗೂ ಮನಸ್ಸಿನಲ್ಲಿರುವ ಚಿಂತೆಗಳೆಲ್ಲ ದೂರವಾಗುತ್ತವೆ. ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಕೇಳಿ ನೋಡಿ. ಜೀವನದ ಎಷ್ಟೋ ಕಷ್ಟ ಮತ್ತು ದುಃಖಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ. ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ. ಯೋಗಯುಕ್ತೋ ವಿಶುದ್ಧಾತ್ಮ ವಿಜಿತಾತ್ಮ ಜಿತೇಂದ್ರಿಯಃ ಸರ್ವಭೂತಾತ್ಮ ಭೂತಾತ್ಮ ಕುರ್ವನ್ನಪಿ ನ ಲಿಪ್ಯತೆ. ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ. ಯೋಗಯುಕ್ತನು, ಶುದ್ಧಾಂತಕರಣಿಯು, ಮನಸ್ಸು ಇಂದ್ರಿಯಗಳನ್ನು ಗೆದ್ದವನು, ಸರ್ವಭೂತಗಳ ಆತ್ಮವೇ ಆತ್ಮವಾಗಿ ಉಳ್ಳವನೂ ಆದ ಪುರುಷನು ಕರ್ಮ ಮಾಡುತ್ತಿದ್ದರೂ ಅಲಿಪ್ತನಾಗಿರುವನು ಎಂದು. ಭಕ್ತರೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ. ಮಂತ್ರ ಕೇಳುವಾಗ ಪಾಹಿ ಮಾಂ ತಂದೆ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಭಕ್ತರೇ, ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಸರ್ತಿ ಕೇಳಿ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ. ಸರ್ಪಸ್ತೋತ್ರಂ ಖಾಂಡವಸ್ಯ ತಥಾದಾಹೇ ಸ್ವರ್ಗಂ ಯೇ ಚ ಸಮಾಶ್ರಿತಾಃ ನಮೋऽस्तु ತೇಭ್ಯಃ ಸುಪ್ರೀತಾಃ ಪ್ರಸನ್ನಾಃ ಸಂತು ಮೇ ಸದಾ.
सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा
सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा
सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रम् खाण्डवस्य तथादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा
सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य ततादाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा
सर्पस्तोत्रं खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पस्तोत्रं खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा।